हरिः ओम् नमः सर्वेभ्यः। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। भाषापाकः द्वितीयः इत्यस्य अद्य एकादशः पाठः। पूर्वस्मिन् पाठे शब्दसाधुत्वचिन्तनम् इत्यस्य अध्ययनं समाप्तम्। अद्य अग्रे सरामः। चतुर्थं प्रकरणं समासप्रकरणम् इत्यस्य अद्य प्रारम्भं कुर्मः। Lots of interesting and significantly complex aspects are waiting to be unfolded. Let's start the journey. तत्र समासप्रकरणे आदौ काचित् पीठिका अस्माभिः स्पष्टरूपेण ज्ञेया। तत्र प्रथमः विषयः अस्ति वृत्तिः इति। प्रायेण बहुभिः अस्य शब्दस्य अर्थः ज्ञायते, अस्मिन् सन्दर्भे पठितम् अस्ति। तथापि अन्येषां कृते नो चेत् पुनरावर्तनार्थम् अत्र किञ्चित् विवृणोमि। वृत्तिः इत्युक्ते किम्? परार्थाभिधानं वृत्तिः इति उच्यते। पर अर्थ अभिधान परार्थाभिधानम्। यत्र अनेके शब्दाः एकत्र आगत्य एकीभूय विशिष्टं भिन्नं पृथक् अर्थं बोधयन्ति, तत्र वृत्तिः अस्ति इति उच्यते। उदाहरणानि पश्यामः। तत्र वृत्तिः पञ्चविधा विद्यते। अतः प्रत्येकं प्रकारस्य एकैकम् उदाहरणम् इदानीं पश्यामः। कृद्वृत्तिः इति तत्र प्रथमः भेदः। कृत् प्रत्ययस्य योजनेन नूतनः अर्थः बोध्यते। यथा यः पचति सः गच्छति इति वाक्यमस्ति। अस्मिन् वाक्ये यः पचति सः इति त्रयः शब्दाः इत्युक्ते अनेके शब्दाः। अनेके इत्युक्ते द्वौ उत अधिकाः शब्दाः एकीभूय यः पचति सः इति त्रयः शब्दाः एकत्र भूत्वा पाचकः इति नूतनस्य शब्दस्य निर्माणं कुर्वन्ति। यः पचति सः इत्यस्यैव स्थाने कृत् प्रत्ययस्य योजनेन पाचकः इति शब्दः सिद्ध्यति। अतः अत्र कृद्वृत्तिः अस्ति इति उच्यते। कृत् प्रत्ययस्य साहाय्येन अनेकानां शब्दानाम् एकत्रीकरणं कृत्वा भिन्नस्य अर्थस्य निर्देशः भवति। पाचकः इति अर्थः यः इत्यस्मात् भिन्नः, पचति इत्यस्मात् भिन्नः, सः इत्यस्मात् अपि भिन्नः। त्रयाणामपि शब्दानां योजनेन पृथग् अर्थः, चतुर्थः अर्थः यः समुदायस्य अर्थः अस्ति। यः पचति सः इति समुदायस्य अर्थः एकेनैव शब्देन स्पष्टीभवति, निर्दिश्यते, उच्यते। तत्र वृत्तिः अस्ति इति वदामः। अपरम् उदाहरणं तद्धितवृत्तिः, द्वितीयः भेदः। तत्र तद्धितप्रत्ययेन नूतनस्य अर्थस्य निर्देशः भवति। दशरथस्य पुत्रः इत्यत्र एतयोः द्वयोः शब्दयोः एकत्रीकरणं कृत्वा दाशरथिः गच्छति इति वक्तुं शक्यते। अत्र अपि दाशरथिः इति शब्देन दशरथस्य पुत्रः इति समुदायस्य अर्थः सिद्ध्यति। दशरथ इति भिन्नः शब्दः, पुत्र इति भिन्नः शब्दः, दाशरथि इत्यत्र सम्पूर्णरूपेण भिन्नः अर्थः स्पष्टीभवति, सिद्ध्यति। अतः अत्रापि वृत्तिः अस्ति इति उच्यते। एतत् सर्वं चिन्तनम् अस्माभिः किमर्थं क्रियमाणम् अस्ति इति चेत् समासः इति अपि एका वृत्तिः अस्ति। समासेन अपि नूतनः अर्थः सिद्ध्यति। सीतायाः पतिः गच्छति इत्यस्मिन् वाक्ये
सीतायाः तथा पतिः एतयोः मेलनेन सीतापतिः इति नूतनः शब्दः नूतने अर्थे भिन्ने अर्थे सिद्ध्यति। भिन्ने अर्थे इत्युक्ते सीता इत्यस्य भिन्नः अर्थः, पति इत्यस्य भिन्नः अर्थः, सीतापति इत्यस्य श्रीरामचन्द्रः इति भिन्नः अर्थः। समुदायस्य अर्थः सीतायाः पतिः इति समुदायस्य अर्थः सीतापतिः अस्ति, तस्य अवयवानाम् अर्थाः भिन्नाः सन्ति इति आशयः। अनेन प्रकारेण एकशेषवृत्तिः इति चतुर्थः भेदः अस्ति। तत्र एकशेषेण नूतनः अर्थः बोध्यते। यथा माता गच्छति पिता च गच्छति इत्यस्य सम्पूर्णस्य वाक्यस्य स्थाने पितरौ गच्छतः इति वक्तुं शक्यते। तत्र माता तथा पिता एतयोः द्वयोः शब्दयोः एकत्रीभवनं यदा भवति तदा एकः एव शब्दः अवशिष्यते। केवलं पिता इति शब्दः अवशिष्यते, माता इति शब्दस्य लोपः भवति, नो चेत् तस्य अदर्शनं भवति। अतः अत्र एकशेषः अस्ति इति उच्यते। अत्र अपि माता इत्यस्य पृथक् अर्थः, पिता इत्यस्य पृथक् अर्थः, पितरौ इत्यस्य द्वौ अपि माता च पिता च माता पितरौ इत्यस्मिन् अर्थे पितरौ इति नूतनः शब्दः प्रयुज्यते। अतः अत्रापि वृत्तिः अस्ति इति उच्यते। अन्तिमः पञ्चमः भेदः सनाद्यन्तधातुवृत्तिः इति। अत्र सनादिप्रत्ययेन नूतनस्य अर्थस्य निर्देशः भवति। यथा सः गर्दभः इव आचरति इति सम्पूर्णस्य वाक्यस्य स्थाने सः गर्दभायते इति वक्तुं शक्यते। अत्रापि गर्दभः इव आचरति इत्येतेषां पदानां मेलनेन तत्र पृथक् पदस्य सनादिप्रत्ययस्य योजनेन पृथक् पदस्य निर्माणं भवति। गर्दभायते इति तत्र नूतनं पदं भिन्ने अर्थे वर्तते। अनेन प्रकारेण संस्कृतव्याकरणे आहत्य पञ्चधा पञ्चप्रकाराणां वृत्तिः वर्तते। कृद्वृत्तिः, तद्धितवृत्तिः, समासवृत्तिः, एकशेषवृत्तिः, सनाद्यन्तधातुवृत्तिः। तत्र षष्ठः भेदः प्रकारः नास्ति। अत्र अन्यः अपि कश्चन विषयः ज्ञेयः। केवलं सन्धिः यत्र वर्तते, केवलं द्वयोः वर्णयोः मेलनं यत्र भवति, तत्र नूतनः अर्थः न सिद्ध्यति। अतः तत्रापि वृत्तित्वं न स्वीक्रियते। यथा इति तथा अपि एतयोः मेलनं कृत्वा इत्यपि इति शब्दः सिद्ध्यति। नो चेत् वने तथा अस्मिन् एतयोः मेलनं कृत्वा वनेऽस्मिन् इति सिद्ध्यति। अत्र इत्यपि नो चेत् वनेऽस्मिन् इति पृथक् पदं नास्ति, तस्य पदसंज्ञा न भवति। यथा सीतायाः पतिः सीतापतिः इत्यत्र सीतापतिः इति पृथक् पदम् अस्ति, तस्य रूपाणि अपि भिन्नानि भवितुमर्हन्ति। तथा वनेऽस्मिन् इत्यत्र केवलं द्वयोः शब्दयोः समुदायः वर्तते, तत्र पृथक् पदं न सिद्ध्यति। इत्यपि इत्यस्मिन् शब्दे अपि पृथक् पदं न सिद्ध्यति। अतः तत्र वृत्तित्वं न स्वीक्रियते, तत्र भिन्नः अर्थः अपि न सिद्ध्यति। अतः सन्धिः इत्यत्र केवलं वर्णमेलनं वर्तते, तत्र अर्थस्य भेदः न जायते। अतः तत्र वृत्तित्वं न स्वीक्रियते। अन्येषु पञ्चसु स्थलेषु कृद्वृत्तिः, तद्धितवृत्तिः इत्यादिषु वृत्तिः अस्ति, भिन्नः अर्थः तत्र सिद्ध्यति इति ज्ञेयम्। इदानीम् एतेषु सर्वेषु विद्यमानः तृतीयः भेदः समासवृत्तिः इत्यस्मिन् विषये किञ्चित् जानीमः। अस्मिन् एव विषये अद्य अस्माभिः लेखानाम् अपि अध्ययनं क्रियते। किं नाम समासः? समसनं, जायिनिङ्ग् टुगेदर् इति समासः इति उच्यते। द्वयोः पदयोः बहूनां वा पदानाम् एकीभवनं भवति, तत्र नूतनं पदं सिद्ध्यति, तस्य समासः, तस्याः प्रक्रियायाः समासः इति नाम दीयते। तत्र अन्ते यः शब्दः सिद्ध्यति
तस्य सामान्यरूपेण समस्तपदम् इति नाम्ना निर्देशः क्रियते। यथा सीतायाः पतिः सीतापतिः, तत्र सीतायाः इति एकं पदं, पतिः इति अपरं पदं, द्वयोः पदयोः मेलनेन सीतापतिः इति तृतीयं पदं भिन्ने अर्थे सिद्ध्यति। तस्य विभक्तिरूपाणि अपि भिन्नानि भवितुम् अर्हन्ति। तस्य पृथग्रूपेण पदत्वम् अस्ति। अतः अत्र सीतापतिः इति नूतनं पदं समासप्रक्रियया सिद्ध्यति इति वदामः। अयं समासः केवलं परस्पर अन्वितयोः इत्युक्ते परस्परसम्बन्धिनोः पदयोः मध्ये एव भवति। द्वयोः पदयोः मध्ये कश्चन सम्बन्धः विद्यते तर्हि एव समासस्य प्रयोगः भवति। एतादृशः सम्बन्धः एव व्याकरणशास्त्रे सामर्थ्यं नाम्ना ज्ञायते। यथा सीतायाः पतिः इति वदामश्चेत् तयोः मध्ये अवश्यं कश्चन सम्बन्धः विद्यते। सीतायाः इति वदामश्चेत् सीतायाः कः इति आकाङ्क्षा अस्ति। तथैव पतिः इति वदामश्चेत् कस्याः पतिः इति तत्र आकाङ्क्षा इति तत्र प्रश्नः उदेति। अतः सीतायाः तथा पतिः एतयोः आकाङ्क्षारूपेण सम्बन्धः वर्तते। आकाङ्क्षादिवशात् एकस्य शब्दस्य उपस्थितौ कः अन्यः शब्दः तत्र भवेत् इति आकाङ्क्षा इत्यस्य अर्थः। आकाङ्क्षादिवशात् विद्यमानः परस्परसम्बन्धः सामर्थ्यं नाम्ना ज्ञायते। समासनिर्माणार्थं सामर्थ्यम् आवश्यकम् अस्ति। सीतायाः पतिः गच्छति इत्यत्र सीतायाः कः इति वदामश्चेत् पतिः, पतिः कस्याः इति वदामश्चेत् सीतायाः। अनेन प्रकारेण द्वयोः शब्दयोः मध्ये अन्वयः, सम्बन्धः, सामर्थ्यं वर्तते। अतः अत्र द्वयोः अपि शब्दयोः मध्ये समासः भवितुम् अर्हति, येन सीतापतिः इति शब्दः सिद्ध्यति। अपरम् उदाहरणं पश्यामः। इदं वाक्यं देवरः सीतायाः पत्युः भ्राता, कनिष्ठः भ्राता देवरः। देवरः सीतायाः पतिः उर्मिलायाः, लक्ष्मणस्य वर्णनं कृतमस्ति। देवरः सीतायाः पतिः उर्मिलायाः। अत्र सीतायाः पतिः इति शब्दद्वयं युगपत् निकटे अवश्यं विद्यते, परन्तु सीतायाः कः इति पृच्छामश्चेत् देवरः इति उत्तरं, न हि पतिः इति उत्तरम्। अनेनैव प्रकारेण पतिः कः इति पृच्छामश्चेत् सीतायाः इति उत्तरं नास्ति, उर्मिलायाः इति उत्तरमस्ति। अतः सीतायाः तथा पतिः एतयोः द्वयोः शब्दयोः मध्ये सामर्थ्यं नास्ति, अन्वयः नास्ति, परस्परसम्बन्धः नास्ति। अतः सामर्थ्यस्य अभावात् अत्र समासः न भवति। यदि अत्र अनुचितरूपेण समासः क्रियते तर्हि देवरः सीतापतिः उर्मिलायाः इति भीषणः प्रयोगः तत्र जायेत, अनर्थकः प्रयोगः। देवरः सीतापतिः उर्मिलायाः गच्छति इति अनर्थकः प्रयोगः तत्र जायेत। अतः अत्र एतादृशः समासः न क्रियते, सामर्थ्यस्य अभावात् अत्र समासः न भवति। एकं तृतीयम् उदाहरणं पश्यामः, a little bit less obvious, less intuitive. जानक्याः सीतायाः पतिः गच्छति। सीता जनकस्य पुत्री अस्ति, अतः जानकी इति अपि तस्याः नाम। अतः विशेषणेन अयं शब्दः अत्र प्रयुक्तः अस्ति। जानक्याः सीतायाः पतिः गच्छति। अत्र किं भवति? सीतायाः इत्यस्य शब्दस्य पतिः इत्यनेन सह अवश्यम् अन्वयः अस्ति। सीतायाः कः इति वदामश्चेत् पतिः इति अवश्यम् उत्तरम्।
परन्तु सीतायाः इति शब्दस्य जानक्याः इत्यनेन सह अपि अन्वयः वर्तते। कीदृशी सीता? जानकी सीता इति उत्तरम्। आकाङ्क्षापद्धतिः यैः अधीता, प्रायेण सर्वैः अधीता स्यात्, तेषां कृते एतत् सर्वं सुलभमस्ति। सीतायाः इत्यस्य पतिः इत्यनेन सह अन्वयः, सीतायाः इत्यस्य जानक्याः इत्यनेन सह अपि अन्वयः। इत्युक्ते पति इति शब्दः केन सह अन्वेति इति पृच्छामश्चेत् केवलं सीतायाः इति शब्देन सह न अन्वेति, अपि तु जानक्याः सीतायाः इति शब्देन सह अन्वेति। The word सीतायाः will tag along जानक्याः wherever it goes. अतः पतिः इति शब्दस्य केवलं सीतायाः इत्यनेन सह सम्पूर्णः अन्वयः नास्ति, अपि तु जानक्याः सीतायाः इत्यनेन सह अन्वयः अस्ति। अतः केवलं सीतायाः इत्यनेन सह तत्र सम्पूर्णं सामर्थ्यं न विद्यते। सामर्थ्यं कुत्र अस्ति? पतिः इति एकः शब्दः, जानकी सीता इति अपरः शब्दः, नो चेत् अपरं पदद्वयम्। जानकी सीता नो चेत् जानक्याः सीतायाः इति पदसमूहः तस्य पतिः इत्यनेन सह सम्बन्धः वर्तते। अतः अस्य पदसमूहस्य एकः अवयवः सीतायाः इति लघु अवयवः, मूलः पदसमूहः तु जानक्याः सीतायाः, तस्य एकः अवयवः एकदेशः इति अपि तस्य निर्देशः क्रियते। सः एकदेशः पतिः इत्यनेन न समस्यते। अतः पतिः इत्यस्य केवलं सीतायाः इत्यनेन सह अन्वयः नास्ति। अतः अत्रापि सामर्थ्यस्य अभावात् एकदेशेन सह अवयवेन सह इति अर्थः समासः न सम्भवति। अतः अत्रापि जानक्याः सीतापतिः गच्छति इति प्रयोगः नैव विद्यते। अतः यत्र समासः करणीयः तत्र आदौ सामर्थ्यम् अस्ति वा, परस्परसम्बन्धः अस्ति वा इति स्पष्टरूपेण दृष्ट्वा एव तदनन्तरं समासस्य चिन्तनं करणीयम् इति इदानीं पीठिकारूपेण अलम् अत्र अस्माकं पुस्तके विद्यमानानां लेखानाम् अध्ययनं प्रारभामहे। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः नवसप्तत्यधिकशततमः पाठः असमर्थसमासः इति। इदानीं पीठिकायाम् अस्माभिः दृष्टं समासस्य कृते सामर्थ्यम् आवश्यकं वर्तते। देवरः सीतायाः पतिः उर्मिलायाः इत्यत्र सीतायाः तथा पतिः एतयोः मध्ये सामर्थ्यं नास्ति, अतः तत्र समासः न भवति। समासनिर्माणार्थं समासप्रक्रियार्थं सामर्थ्यम् आवश्यकम् इति स्थिते यद्यपि समासविध्यर्थं सामर्थ्यम् आवश्यकम्, तथापि कुत्रचित् सामर्थ्यं विना समासः कृतः दृश्यते। बहु विरलानि एतादृशानि उदाहरणानि प्रयोगे विद्यमानाः ये शब्दाः असमर्थसमासेनैव सिद्ध्यन्ति, येषां कृते सामर्थ्यं नास्ति तथापि समासः कृतः दृश्यते, तेषां साधुत्वज्ञापनस्य अयं प्रपञ्चः। अतः एतादृशः समासः यत्र सामर्थ्यं नास्ति सः असमर्थसमासः नाम्ना ज्ञायते। सामर्थ्यं नास्ति अतः असमर्थसमासः। यत्र पूर्वपदेन नो चेत् उत्तरपदेन सह अन्वयः नास्ति तत्रापि समासः भवति इति आशयः।
अयं समासः पृथग् रूपेण पञ्चमः भेदः षष्ठः भेदः इति न परिगण्यते। सः समासः अन्येषु एव भेदेषु कुत्रचित् परिगण्यते। इत्युक्ते तत्पुरुषसमासः भवेत्, बहुव्रीहिसमासः भवेत्, परन्तु तत्र सामर्थ्यं नास्ति। कस्मिंश्चित् तत्पुरुषसमासे सामर्थ्यं नास्ति चेत् सः असमर्थसमासः इति वदामः इत्येव अत्र आशयः। अतः अयं समासः पृथग् भेदरूपेण न परिगण्यते, अपि तु प्रयुक्तानां विशिष्टशब्दानां साधुत्वज्ञापनार्थम् एव अस्य निर्माणं कृतमस्ति, तदेव अस्य प्रयोजनम्। भाष्यकारेण महाभाष्ये आहत्य असमर्थसमासस्य केवलं त्रीणि उदाहरणानि दत्तानि सन्ति। सुडनपुंसकस्य इत्यस्मिन् सूत्रे भाष्ये भाष्यकारः ब्रूते असमर्थसमासः च अयं द्रष्टव्यः। अयम् इत्युक्ते किम्? सुडनपुंसकस्य इत्यस्मिन् सूत्रे विद्यमानः अनपुंसकस्य इति शब्दः वस्तुतः असमर्थसमासेन निर्मितः अस्ति इति ज्ञेयम् इति अत्र भाष्यकारस्य आशयः। इदानीं सुडनपुंसकस्य इति सूत्रस्य अध्ययनं नापेक्ष्यते, तत्र विद्यमानः अनपुंसकस्य इति असमर्थसमासः कथमस्ति इत्यस्य अध्ययनम् अपि नापेक्ष्यते। परन्तु तत्र भाष्ये त्रीणि नूतनानि उदाहरणानि दत्तानि सन्ति, तेषाम् अध्ययनं भवतां पुस्तके, भवतां लेखे कृतमस्ति। अतः अत्र सुडनपुंसकस्य इत्यस्मिन् सूत्रे भाष्ये भाष्यकारः वदति असमर्थसमासः च अयम् इत्युक्ते अनपुंसकस्य इति शब्दः असमर्थसमासः द्रष्टव्यः। तदनन्तरं वाक्यद्वयं किञ्चित् विद्यते, मया न लिखितम्, आवश्यकं नास्ति, परन्तु तदनन्तरं असमर्थसमासस्य त्रीणि उदाहरणानि तेन तत्र पाठितानि सन्ति। असूर्यं पश्यानि मुखानि एकम्, अपुनर्गेयाः श्लोकाः, अश्राद्धभोजी ब्राह्मणः इति त्रीणि उदाहरणानि युष्माकम् अध्ययनार्थं वर्तन्ते। अतः एतानि क्रमेण पश्यामः। तत्र प्रथमम् असूर्यं पश्यानि मुखानि। पूर्वस्मिन् काले राजदाराः, the royal women, they used to stay inside their royal chambers. Antapure eva taha nivasanti sma. They never used to come out in the garden or in the open area, probably for security or other reasons. And therefore, they never got to see the sunlight. They never got to see the clear sky and so on. They were only confined within four walls. तस्य निर्देशार्थम् अत्र असूर्यं पश्य इति शब्दः व्याकरणे पाठितः अस्ति। सूर्यं न पश्यति, नेवर गोज आउट एंड सीज द सन, तत्र प्रकोष्ठे एव नित्यं तिष्ठति, सा असूर्यं पश्या राजपत्नी, राजस्त्री, दासी इति किञ्चित् वक्तुं शक्यते। अतः असूर्यं पश्य इति शब्दः कथं सिद्ध्यति? असूर्यललाटयोर्दृशितपोः इति कृदन्तप्रकरणे तृतीयाध्याये द्वितीये पादे विद्यमानं सूत्रम्। अनेन सूत्रेण दृश इति धातोः खश् इति कश्चन प्रत्ययः क्रियते। दृशधातोः अयं खश् इति प्रत्ययः कदा भवति? सर्वदा न भवति, अपि तु असूर्य इति शब्दः तस्मात् पूर्वं विद्यते चेत् भवति। इत्युक्ते असूर्यं पश्यति, इफ यू टेक अ सेंटेंस असूर्यं पश्यति, तत्र असूर्य शब्दात् दृश धातुः ततः खश् इति प्रत्ययः भवति। इदानीं पश्यामः असूर्यं पश्यति इति वाक्ये असूर्यम् इति किम् अस्ति? तत्र नये समासः अस्ति, परन्तु नये समासे यः नकारः तस्य केन सह अन्वयः? न सूर्यः इत्यनेन अन्वयः अस्ति उत न पश्यति इत्यनेन अन्वयः अस्ति इति पृच्छामश्चेत् न इति शब्दस्य
पश्यति इत्यनेन सह अन्वयः अस्ति. The negation has been done on the action. It is not been done on the sun. They are not seeing 100 things. They are not seeing clear sky. They are not seeing the garden. They are not seeing sun, moon, stars, and so on. The negation is on pashyati, na pashyati. Kim na pashyati, suryam na pashyati, chandram na pashyati, pushpani na pashyati, iti sarvam. Sa na pashyati. अतः न इत्यस्य वस्तुतः अन्वयः पश्यति इत्यनेन सह अस्ति, परन्तु समासः सूर्य इति भिन्नेन पदेन सह कृतः दृश्यते. असूर्यः इत्यत्र न इत्यस्य अन्वयः पश्यति इत्यनेन सह विद्यते, सूर्य इत्यनेन सह न विद्यते. अतः असूर्यः इति असमर्थ समासः अस्ति इति आशयः. असूर्यं पश्यानि मुखानि, the faces that have never seen the sun. असूर्यं पश्यानि मुखानि इत्यत्र समासद्वयं वर्तते. असूर्यं पश्य, this whole word is upapada samasa, that is भिन्न. असूर्यं पश्य इत्यत्र विद्यमानं पूर्वपदम् असूर्य इति तत्र असमर्थ समासः अस्ति. अतः असूर्यः इति असमर्थसमासः सः एव विषयः भट्टोजी दीक्षितेन असूर्यं ललाटयोर्दृशितपोः इत्यस्मिन् सूत्रे अपि स्पष्टीकृतः वर्तते. असूर्यम् इति असमर्थसमासः दृशिना नयः सम्बन्धात्, नय इत्यस्य अन्वयः दृश इत्यनेन सह सूर्य इत्यनेन सह नास्ति. अतः दृशिना नयः सम्बन्धात् असूर्य इति असमर्थसमासः सूर्यं न पश्यन्ति इति असूर्यं पश्याः राजदाराः इति अत्र सम्पूर्णं वाक्यम्. अनेन प्रकारेण असूर्यं पश्यानि इत्यत्र असूर्यम् इति असमर्थसमासः. तत्र विद्यमानं द्वितीयं तृतीयं च उदाहरणम् अनेनैव प्रकारेण वर्तते, झटिति द्रष्टुं शक्यते. अपुनर्गेयाः श्लोकाः, the verses that should not be sung second time, should not be repeated. अपुनर्गेयाः श्लोकाः इत्यत्र अपुनः इति पूर्वपदं, गेयः इति उत्तरपदम्. अपुनः इत्यत्र न इत्यस्य समासः पुनः इत्यनेन सह कृतः अस्ति, परन्तु तस्य अन्वयः गेयः इत्यनेन सह भवति. Repeated what? Not to be sung. So पुनरेकवारं न गेयः इति अर्थः. अतः अत्र अपुनर्गेयः श्लोकः इत्यत्रापि गेय इत्यनेन सह न इत्यस्य अन्वयः, परन्तु पुनर् इत्यनेन सह तस्य समासः. अतः इदम् असमर्थसमासस्य उदाहरणम्. तृतीयम् उदाहरणमपि तादृशमेव. अश्राद्धभोजी ब्राह्मणः अश्राद्धं भुङ्क्ते इति विग्रहः. अश्राद्धं भुङ्क्ते इति शीलम्. भाय तत्र नियमाः सन्ति. श्राद्धस्य भोजनं क्रियते चेत् किञ्चित् पापस्य वर्धनं भवति. तस्य क्षालनार्थं गृहं गत्वा सहस्रवारं अष्टोत्तरशतवारं वा गायत्री जपः करणीयः इति केचन नियमाः तत्र वर्तन्ते. अतः केचन पण्डिताः श्राद्धस्य भोजनं नैव खादन्ति, नैव गृह्णन्ति, नैव स्वीकुर्वन्ति. तादृशाः ब्राह्मणाः अश्राद्धभोजिनः ब्राह्मणाः. तत्र इणिनि इति प्रत्ययः अस्ति. सूत्रं सुप्यजातौ निनिस्ताच्छील्ये तस्य अध्ययनं नावश्यकम्. परन्तु तत्र अश्राद्धं भुङ्क्ते इत्यत्र पुनरेकवारं नये समासस्य अन्वयः भुङ्क्ते इत्यनेन सह अस्ति. श्राद्धस्य भोजनं न कुर्वन्ति, श्राद्धं न भुङ्क्ते इति आशयः. अतः अत्र अश्राद्धं भुङ्क्ते इत्यत्रापि न इत्यस्य अन्वयः भुङ्क्ते इत्यनेन सह, परन्तु समासः श्राद्धम् इत्यनेन सह. अतः अत्रापि असमर्थसमासः इति स्वीक्रियते. अनेन प्रकारेण अत्र अस्मिन् लेखे त्रयः शब्दाः असूर्यं पश्य, अपुनर्गेय, अश्राद्धभोजी
इति पाठिताः वर्तन्ते, तथा च एतेषु असमर्थसमासः कथमस्ति इति अपि अत्र स्पष्टीकृतमस्ति। अत्रैव भवतां पुस्तके विद्यमानस्य 69-शततमस्य पाठस्य अध्ययनं समाप्तम्। भाषापाकः द्वितीयः इत्यस्मिन् पुस्तके विद्यमानः 80-शततमः पाठः समासे एकदेशान्वयः इति। तत्र द्वितीयाध्यायस्य प्रथमपादस्य प्रथमं सूत्रं समर्थः पदविधिः इति अस्ति। अस्मिन् सूत्रे भाष्यकारेण एकं बहु प्रसिद्धं वाक्यम् इदानीं तस्मिन् समये तेन स्थापितम्, इदानीं प्रसिद्धता लब्धा, परन्तु तादृशं वाक्यं तत्र स्थापितमस्ति। सविशेषणानां वृत्तिः न वृत्तस्य वा विशेषणयोगो न। Anytime you study complex advanced grammar, this is something that you will definitely have to learn. सविशेषणानां वृत्तिर्न वृत्तस्य वा विशेषणयोगो न। कः अर्थः? विशेषणेन सह विद्यमानः शब्दः समासे भागं न गृह्णाति। पूर्वमपि अस्माभिः दृष्टं पीठिकायाः अध्ययनसमये, तदेव उदाहरणम् इदानीम् आदौ पश्यामः। सीतायाः पतिः गच्छति इत्यत्र सीतायाः इत्यस्य पतिः इत्यनेन अन्वयः, पतिः इत्यस्य सीतायाः इत्यनेन अन्वयः, अतः अत्र समासः अवश्यं भवति। परन्तु जानक्याः सीतायाः पतिः गच्छति इत्यत्र सविशेषणम्, सीता इति शब्दः विशेषणेन सह अस्ति, जानकी सीता इति निर्देशः क्रियते। अस्मिन् स्थले भाष्यकारः किं वदति? सविशेषणानाम् इत्युक्ते यः शब्दः विशेषणेन सह प्रयुक्तः अस्ति तस्य विषये वृत्तिर्न, वृत्तिः न भवति। रिमेम्बर्, पीठिकायाम् अस्माभिः पञ्चधा वृत्तिः अस्ति इति उक्तमस्ति इति पठितमस्ति। तत्र विद्यमाना अन्यतमा वृत्तिः समासवृत्तिः इति। अयं समासः अपि अत्र न भवति यदि विशेषणस्य अत्र उपस्थितिः विद्यते इति आशयः। अतः अनेनैव सिद्धान्तेन, अनेनैव नियमेन, अनेनैव न्यायेन, अनेनैव वाक्येन जानक्याः सीतायाः पतिः गच्छति इत्यत्र सीतायाः इति शब्दस्य जानक्याः इति विशेषणं तत्र प्रधानः सम्बन्धः, तदनन्तरं जानक्याः सीतायाः इति सम्पूर्णस्य समुदायस्य पतिः इत्यनेन सह सम्बन्धः। अतः पतिः इति शब्दः तस्य समुदायस्य एकेन अंशेन सह न समस्यते। इत्युक्ते पतिः इति शब्दः केवलं सीतायाः इत्यनेन सह समासे भागं न गृह्णति। सीतायाः is tightly coupled with janakyaha, and you cannot have a samasa of janakyaha sitayaha with patihi. There are no sutras for that. You can have a samasa of सीतायाः and patihi, परंतु तथा न भवति। किमर्थं न भवति इति चेत् तत्र केवलं सीतायाः इति शब्दस्य पृथक् निष्कासनं कृत्वा समासे तस्य स्थापनं कर्तुं न शक्यते। अतः केवलं सीतायाः इत्यस्य इत्युक्ते एकदेशस्य, एकदेश इत्युक्ते अवयवः, a part of a group is called एकदेश। एकदेशस्य इत्युक्ते अवयवस्य पतिः इत्यनेन सम्पूर्णरूपेण अन्वयः नास्ति, अतः अत्र समासः न सम्भवति। अतः अत्र जानक्याः सीतापतिः गच्छति इति रूपम् इति प्रयोगः न सम्भवति। अन्यदुदाहरणं पुस्तके दत्तमस्ति। राज्ञः मातङ्गः गजः हस्ति इति अर्थः। राज्ञः मातङ्गः इत्यत्र राजमातङ्गः इति सरलं षष्ठीतत्पुरुषसमासः भवितुम् अर्हति, परन्तु राज्ञः इति शब्दस्य तत्र विशेषणं विद्यते, रुद्ध
रुद्धस्य राज्ञः, रुद्ध इत्युक्ते समृद्ध सम्पन्नः, सः राजा समृद्धः अस्ति, अतः तस्य निर्देशः समृद्धः नो चेत् रुद्धः राजा तस्य मातङ्गः, अतः रुद्धस्य राज्ञः मातङ्गः इति अनेन प्रकारेण यदि वाक्यं क्रियते तर्हि पुनरेकवारं राज्ञः इति शब्दस्य रुद्धस्य इति विशेषणं तत्र वर्तते, सविशेषणानां वृत्तिर्न, अतः राज्ञः इति शब्दः मातङ्गः इत्यनेन न समस्यते, रुद्धस्य राजमातङ्गः इति न सम्भवति। अस्य सम्पूर्णस्य वचनस्य अस्य उदाहरणस्य कः अर्थः, कः आशयः? दिस् लास्ट लाइन इज एक्स्ट्रीमली इंपॉर्टेंट। यत्र कस्यचन शब्दस्य पतिः इति शब्दस्य पदसमुदायेन सह सम्बन्धः विद्यते। पतिः is having an अन्वय with the entire word जानक्याः सीतायाः, पदसमुदायेन सह अन्वयः विद्यते, तत्र सः शब्दः तस्य समुदायस्य नो चेत् पदयुगलस्य एकेनैव शब्देन एकदेशेन अवयवेन न समस्यते इति आशयः। इदानीम् एतत् सर्वं ज्ञात्वा किञ्चित् अग्रे गच्छामः। अस्मिन्नेव पाठे इतोपि महती चर्चा विद्यते, परन्तु तस्मात् पूर्वम् एका व्याकरणविशिष्टा संज्ञा अस्माभिः ज्ञेया। अस्याः संज्ञायाः अध्ययनात् अनन्तरं पुनरेकवारम् एकदेशः समासः न भवति इति सर्वं पुनः पश्यामः। तत्र नित्यसापेक्षः शब्दः इति काचित् संज्ञा अस्ति। नित्यसापेक्षः शब्दः इत्युक्ते किम्? सः शब्दः यस्य उच्चारणेन, यस्य उच्चारणात् कस्य इति तत्र जिज्ञासा उत्पद्यते। यथा गुरुः इति वदामि चेत् कस्य गुरुः इति प्रश्नः आगच्छति। यावत् पर्यन्तं शिष्यः नास्ति तावत् पर्यन्तं सः मनुष्यः गुरुः इति न वक्तुं शक्यते, तस्य निर्देशः गुरु इत्यनेन न भवितुमर्हति। एवमेव शिष्यः, यावत् पर्यन्तं गुरुः नास्ति तावत् पर्यन्तं सः मनुष्यः शिष्यः अस्ति इति वक्तुं न शक्यते। अतः गुरु इति वदामश्चेत् कस्य गुरुः, शिष्यः इति वदामश्चेत् कस्य शिष्यः। पतिः, the word patihi automatically implies there would be a wife, so patihi ityukte kasyaha patihi, patni ityukte kasya patni, भक्तः इत्युक्ते तत्र कः ईश्वरः, नो चेत् कः स्वामी, स्वामी इति अस्ति चेत् कः भक्तः। अनेनैव प्रकारेण अनन्तरम् इति वदामः चेत् कस्य अनन्तरम्। अनेनैव प्रकारेण केचन शब्दाः, बहवः शब्दाः सन्ति ये नित्यसापेक्ष शब्दाः सन्ति, येषाम् उपस्थितौ अन्यपदार्थस्य अपेक्षा वर्तते। नित्यसापेक्षः शब्दः सर्वदा अन्यपदम् अवश्यम् अपेक्षते इति अर्थः। रामः इति शब्दः दृश्यते, स्वीक्रियते चेत् तत्र कस्य रामः इति प्रश्नः न उदेति। अतः रामः, सीता, फलं, बालः एते शब्दाः तत्र नित्यसापेक्ष शब्दाः न सन्ति, परन्तु बहवः शब्दाः अत्र निर्दिष्टाः। गुरुः इति अस्ति, शिष्यः इति अस्ति, पतिः इति अस्ति, एते सर्वे शब्दाः अवश्यं नित्यसापेक्ष शब्दाः इति नाम्ना ज्ञायन्ते। इदानीम् अस्य नित्यसापेक्षः इति शब्दस्य अस्माभिः अध्ययनं किमर्थं कृतम्? अंडरस्टैंड दिस पॉइंट, एक्स्ट्रीमली क्रुशियल। तत्पुरुषसमासे उत्तरपदं सर्वदा नित्यसापेक्षम् अस्ति। किमर्थम्? उत्तरपदस्य उपस्थितौ कस्य इति प्रश्नः क्रियते चेत्, नो चेत् कस्मात्, केन, एतादृशः प्रश्नः क्रियते चेत् तत्र पूर्वपदम् उत्तररूपेण लभ्यते, तर्हि एव तत्र समासः सम्भवति। यथा पतिः इति उत्तरपदं कस्य पतिः नो चेत् कस्याः पतिः इति वदामश्चेत् सीतायाः इति तत्र उत्तरं, तदनन्तरं सीतायाः पतिः एतयोः समासं कृत्वा सीतापतिः इति शब्दः सिद्ध्यति।
पुरुषः इत्युक्ते सेवकः। कस्य पुरुषः? राज्ञः पुरुषः। तर्हि तत्र पुनरेकवारं राज्ञः इति शब्दः उपतिष्ठते, तयोः समासः भवति। अतः यदि उत्तरपदं नित्यसापेक्षं नास्ति तत्पुरुषसमासे, तर्हि समासः एव न सम्भवति। If by looking at the Uttarapada you do not get the question kasya or something similar, तत्र पूर्वपदमपि न आगच्छति, तर्हि कथं समासः भवेत्? अतः तत्पुरुषसमासे उत्तरपदं नित्यसापेक्षं विद्यते, उत्तरपदस्य उच्चारणेन कस्येति जिज्ञासा अवश्यं भवति। परन्तु तादृशं पूर्वपदस्य विषये वक्तुं न शक्यते। सीतायाः इत्यत्र कस्य सीतायाः नो चेत् कस्याः सीतायाः इति अन्वयः न सम्भवति। सीतायाः किम् इति प्रश्नः अवश्यं वर्तते, परन्तु सः भिन्नः प्रश्नः। अत्र कस्य इति सम्बन्धस्य जिज्ञासा भवेत्। भिन्नानां प्रकारकाणां सम्बन्धः वर्तते, प्रामुख्येन कस्य इति सम्बन्धः अत्र स्वीक्रियते, अतः अत्र सम्बन्धस्य जिज्ञासा भवेत्। अतः अत्र सीतायाः इत्यत्र कस्य सीतायाः, कस्याः वा सीतायाः इति प्रश्नः न उदेति। अतः पूर्वपदं नित्यसापेक्षं नास्ति, परन्तु उत्तरपदम् अवश्यं नित्यसापेक्षम् अस्ति। उत्तरपदम् अवश्यमेव नित्यसापेक्षं भवेत्, नो चेत् समासः एव न सम्भवति। इति स्थिते कुत्रचित् पूर्वपदम् अपि नित्यसापेक्षं भवति। See this point. गुरोः कुलम्, the family of the guru. गुरोः कुलम् गुरुकुलम् इति पश्यामः। तत्र कुलम् इति शब्दः नित्यसापेक्षः अस्ति। कस्य कुलम्, whose family इति प्रश्नः तत्र भवति। किम् उत्तरं? गुरोः कुलम्। अतः गुरोः इति शब्दः तत्र पूर्वपदरूपेण तत्र उपतिष्ठते। परन्तु गुरु इति शब्दः स्वयमपि नित्यसापेक्षः अस्ति। इत्युक्ते गुरुः इति शब्दः उच्चार्यते चेदपि कस्य गुरुः इति प्रश्नः तत्र अवश्यम् उदेति। अतः गुरुकुलम् इत्यत्र उत्तरपदम् इत्युक्ते कुलं नित्यसापेक्षम् अस्ति एव, परन्तु पूर्वपदं गुरुः इति अपि नित्यसापेक्षम् अस्ति। अतः तत्र कस्य गुरुः इति अवश्यं प्रश्नः करणीयः। तादृशस्य प्रश्नस्य उत्तरं यदा लभ्यते देवदत्तस्य गुरुः, तर्हि तत्र देवदत्तस्य गुरोः कुलम् इति सम्पूर्णं वाक्यं भवति। गुरोः कुलम् इति अपि वाक्यमस्ति, परन्तु तत्र सम्पूर्णः अर्थः न स्पष्टीभवति, यतः गुरुः इति पूर्वपदः अपि नित्यसापेक्षः वर्तते। अतः गुरुः इत्यस्य विषये अपि कस्य गुरुः इति तत्र प्रश्नः उदेति। अतः देवदत्तस्य गुरोः कुलम् इति अत्र सम्पूर्णं वाक्यम्। इदानीं पश्यामः, देवदत्तस्य गुरोः कुलम् इति सम्पूर्णवाक्यं यदि अस्ति, तर्हि कुलम् इति शब्दस्य देवदत्तस्य गुरुः इति समुदायेन सह अन्वयः। पूर्वं यथा अस्माभिः दृष्टं, जानक्याः सीतायाः पतिः इत्यत्र पतिः इति शब्दस्य जानक्याः सीतायाः इति युगलेन समुदायेन सह सम्बन्धः, तथैव अत्रापि देवदत्तस्य गुरोः कुलम् इत्यस्मिन् वाक्ये कुलम् इति शब्दस्य केवलं गुरोः इत्यनेन सम्बन्धः न, अपि तु देवदत्तस्य गुरोः इति पदसमुदायेन सह अन्वयः, पदसमुदायेन सह सम्बन्धः, तेन सह सामर्थ्यम्। अस्यां स्थितौ यथा पूर्वस्मिन् उदाहरणे जानक्याः सीतायाः पतिः इत्यत्र सीतायाः पतिः इति समासः एकदेशेन न सम्भवति, तथैव अत्रापि देवदत्तस्य गुरोः कुलम् इत्यत्र गुरोः इति एकदेशेन कुलम् इति शब्दस्य समासः न सम्भवति। इत्युक्ते देवदत्तस्य गुरुकुलम् इति अनिष्टः प्रयोगः
इति अत्र निर्णयः क्रियते। यथा पूर्वं जानक्याः सीतापतिः इति अनिष्टः प्रयोगः सविशेषणानां वृत्तिर्न, अत्र विशेषणं तु नास्ति परन्तु सिद्धान्तः समानः एव। युगपत् इत्युक्ते देवदत्तस्य गुरोः इति समुदायस्य अन्वयः, अतः तस्य एकदेशिना सह इत्युक्ते गुरोः इत्यनेन सह कुलम् इत्यस्य समासः न सम्भवेत्। अतः देवदत्तस्य गुरुकुलम् इति प्रयोगः अनिष्टः भवति इति आपत्तिः। यथा यतः देवदत्तस्य गुरुकुलम् इति अवश्यं साधु प्रयोगः। We many times end up using the word देवदत्तस्य गुरुकुलम, देवदत्तस्य गुरुकुलम इति साधु प्रयोगः अस्ति, परन्तु पूर्वं यः सिद्धान्तः अस्माभिः दृष्टः तेन सिद्धान्तेन तस्यैव सिद्धान्तस्य प्रयोगेन अत्र देवदत्तस्य गुरोः कुलम् इत्यत्र एकदेशिना सह अन्वयः न सम्भवति। अतः देवदत्तस्य गुरुकुलम् इति वस्तुतः अनिष्टः प्रयोगः इति अत्र निर्णयः क्रियते। परन्तु इति स्थिते अस्य प्रयोगस्य इत्युक्ते देवदत्तस्य गुरुकुलम् इत्यस्य प्रयोगस्य भाषायाम् अवश्यं साधुत्वं विद्यते। एतादृशं साधुत्वं कथं ज्ञापनीयम्, एतादृशं साधुत्वं कथं स्पष्टीकर्तव्यम् इति चेत् तत्र वाक्यपदीये भर्तृहरिणा एकः सिद्धान्तः प्रोक्तः अस्ति। In Vakyapadiyam, Bhartruhari says, Sambandhi Shabdaha Sapekshah Nityam Sarvam Samasyate. तत्र वस्तुतः द्वौ श्लोकौ स्तः, चतस्रः पङ्क्तयः सन्ति। तत्र एका एव पङ्क्ति मया अत्र निर्दिष्टा अस्ति, अन्याः पङ्क्तयः तिस्रः मया दर्श्यन्ते। परन्तु तत्र इदानीम् एतत् जानीमः, सम्बन्धि शब्दः सापेक्षः नित्यं सर्वं समस्यते इति किञ्चन वाक्यं भर्तृहरिणा वाक्यपदीये उक्तमस्ति इति कश्चन श्लोकः उक्तः वर्तते। कः अस्य अर्थः? सापेक्षः इत्युक्ते नित्यसापेक्षः। लुक् ऑन द लास्ट स्लाइड। नित्यसापेक्षः तस्यैव निर्देशः सापेक्षः इत्यनेन क्रियते। सापेक्षः सम्बन्धि शब्दः अवश्यं समस्यते। नित्यसापेक्षः सम्बन्धि शब्दः अवश्यं समस्यते। देवदत्तस्य गुरोः कुलम् इत्यत्र गुरोः इति नित्यसापेक्षं पूर्वपदं, यद्यपि देवदत्तस्य गुरोः इति समूहस्य एकदेशरूपेण विद्यमानम् अस्ति, तथापि एतत् पदं कुलम् इत्यनेन सह अवश्यं समस्येत, समस्यते इति अत्र भर्तृहरेः वाक्यस्य आशयः। तत्र कश्चन अन्यः अर्थः अपि अस्ति, इदानीं स्पष्टीकरोमि। विग्रहवाक्येन इत्युक्ते देवदत्तस्य गुरोः कुलम् इति विग्रहवाक्येन अस्माकं मनसि कश्चन अर्थः उद्भवति। सः एव अर्थः यदि समस्तपदस्य प्रयोगेन अपि जायेत, इत्युक्ते देवदत्तस्य गुरोः कुलम् इति उक्त्वा यः अर्थः उद्भवति, उत्पद्यते, अस्माकं मनसि जायते, सः एव अर्थः देवदत्तस्य गुरुकुलम् इत्येव अपि वाक्येन भवति। There is no semantic difference between देवदत्तस्य गुरोः कुलम् and देवदत्तस्य गुरुकुलम्। भाषायां देवदत्तस्य गुरुकुलम् इति शब्दस्य अपि इति वाक्यस्य अपि सः अपि एव अर्थः देवदत्तस्य गुरोः कुलम्। अतः विग्रहवाक्येन यः अर्थबोधः सः एव समस्तपदेन अपि अर्थबोधः। देवदत्तस्य गुरोः कुलम् इति विग्रहवाक्येन यः अर्थबोधः सः एव देवदत्तस्य गुरुकुलम् इति समस्तपदेन अर्थबोधः भवति। एतेषु स्थलेषु नित्यसापेक्ष शब्दस्य विषये अपि एकदेशस्य अन्वयः अङ्गीक्रियते। एकदेशेन समासः भवति, तत्र सामर्थ्यं स्वीकर्तव्यम् इति आशयः। अतएव देवदत्तस्य गुरोः कुलम् इत्यत्र
कुलम इति शब्दस्य वस्तुतः तु देवदत्तस्य गुरोः इति समुदायेन सह अन्वयः। तथापि तस्य एकदेशः एकः अवयवः गुरोः इत्यनेन समासः क्रियते चेत् अर्थभेदः न भवति। गुरोः कुलं गुरुकुलं देवदत्तस्य गुरुकुलं सः एव अर्थः। अतः अत्र अर्थभेदः न जायते। अतः तादृशः समासः अवश्यं सम्भवति येन देवदत्तस्य गुरुकुलम् इति प्रयोगः सिद्ध्यति। पूर्वपदम नित्य सापेक्षम अस्ति। पूर्व, रिमेंबर, उत्तर पद इज ऑलवेज नित्य सापेक्ष। वी आर टॉकिंग अबाउट पूर्वपद। पूर्वपदम नित्य सापेक्षम अस्ति चेदपि तेन सह इत्युक्ते पद समूहस्य पद समुदायस्य एकदेशेन सह देवदत्तस्य गुरोः इति पदसमुदायः तस्य एकदेशः गुरोः इति तेन सह उत्तरपदस्य कुलम् इत्यस्य समासः अर्थभेदे असति, when अर्थभेद is not there, अर्थभेदे असति अवश्यं संभवति। पुनरेकवारम् इदं वाक्यं वदामि। पूर्वपदं नित्यसापेक्षमस्ति चेदपि तेन सह इत्युक्ते पदसमूहस्य एकदेशेन सह उत्तरपदस्य समासः अर्थभेदे असति अवश्यं संभवति इति आशयः। अनेनैव प्रकारेण बहूनि उदाहरणानि भाष्ये व्याख्यानेषु विद्यन्ते। देवदत्तस्य गुरोः पुत्रः देवदत्तस्य गुरुपुत्रः इति प्रयोगः भाषायाम् अस्ति। देवदत्तस्य गुरुपुत्रः इत्युक्ते देवदत्तस्य पुत्रः इति न, देवदत्तस्य गुरोः पुत्रः देवदत्तस्य गुरुपुत्रः। अत्रापि गुरोः पुत्रः गुरुपुत्रः इति अस्तु, परन्तु यदि देवदत्तस्य इति शब्दः तत्र स्वीक्रियते तर्हि देवदत्तस्य गुरोः इति समुदायस्य पुत्रः इत्यनेन अन्वयः। अतः तत्र एकदेशेन सह समासः न संभवति, परन्तु भर्तृहरिणा उक्तमस्ति संबंधि शब्दः सापेक्षः नित्यं सर्वसमस्यते। अतः अत्र देवदत्तस्य गुरोः पुत्रः इत्यत्र गुरोः इति शब्दस्य पुत्रः इत्यनेन समासे कृते देवदत्तस्य गुरुपुत्रः इति शब्दः सिद्ध्यति। अनेनैव प्रकारेण देवदत्तस्य दासस्य भार्या देवदत्तस्य दासभार्या, देवदत्तस्य पितुः कुलं देवदत्तस्य पितृकुलं, पत्रिकायाः पठनस्य अनन्तरम्, अत्रापि पठनस्य अनन्तरम् इति वदामश्चेत् कस्य पठनं, पूर्वपदस्य विषये अपि नित्यसापेक्षता अस्ति। अतः अत्र पत्रिकायाः पठनम् इति समुदायस्य अनन्तरमित्यनेन सह सम्बन्धः। तथापि तस्य एकदेशः पठनं, तस्य अनन्तरमित्यनेन समासः भवति पत्रिकायाः पठनान्तरम्। भवतः आगमनस्य अनन्तरं भवतः आगमनानन्तरम्। अनेन प्रकारेण बहुषु स्थलेषु यत्र पूर्वपदम् अपि नित्यसापेक्षं वर्तते तत्रापि अनया कारिकया अस्याः कारिकायाः साहाय्येन पूर्वपदस्य उत्तरपदेन सह इत्युक्ते समुदायस्य एकदेशस्य उत्तरपदेन सह समासः अवश्यं सम्भवति। अस्मिन्नेव सन्दर्भे श्नान्ताषट् इत्यस्मिन् सूत्रे प्रौढमनोरमायां कश्चन क्लिष्टः परिच्छेदः, कश्चन क्लिष्टः विषयः वर्तते। प्रौढमनोरमा इति ग्रन्थः सिद्धान्तकौमुद्याः व्याख्यारूपेण भट्टोजीदीक्षितेन एव रचितः अस्ति। भट्टोजीदीक्षितः सिद्धान्तकौमुदीं तथा तस्य उपरि व्याख्यां प्रौढमनोरमाम् अपि विरचितवान्। द्वयोः अपि रचना तेनैव कृता। तत्र प्रौढमनोरमायां विद्यमानः अयं परिच्छेदः, इदं वाक्यं नो चेत् अयम् अंशः तत्र भवतां पुस्तके दत्तः अस्ति। पठामः। यत्र उपसर्जन पदार्थः, I'll read the whole thing and I'll explain. यत्र उपसर्जन पदार्थः ससंबंधिकः तत्र द्वैविधा, सापेक्षोऽपि समस्यते इति एका,
प्रधानपदार्थस्यैव कुलादेः गुर्वादिना इव देवदत्तादिना अपि सम्बन्धः स च गुरुणा सह उत्पत्तिगर्भः देवदत्तेन सह तु तदीयगुरूत्पाद्यत्वस्वरूपो गुरुघटित इति द्वितीया विधा उक्तं च हरिणा हरिणा इत्युक्ते भर्तृहरिणा and then these four lines are given संबंधि शब्दः सापेक्षो नित्यं सर्वः समस्यते मया इदानीम् उक्तं वाक्यवत्सा व्यपेक्षा हि वृत्तावपि न हीयते समुदायेन सम्बन्धो येषां गुरुकुलादिना सम्पृश्यावयवांस्ते तु युज्यन्ते तद्वता सह Pashyamaha. This is not at all easy. It's indeed complex. Let's try to decipher it. Asya सरल भाषायाम् अर्थः तु मया पूर्वमेव उक्तः अस्ति कः अर्थः तत्र पूर्वस्मिन् स्लाइड् मध्ये एव अत्र सरल भाषया अर्थः उक्तः अस्ति पूर्वपदं नित्यसापेक्षम् अस्ति चेदपि तेन सह उत्तरपदस्य अर्थभेदे असति समासः सम्भवति इत्येव अस्य वाक्यस्य अस्य परिच्छेदस्य अर्थः परन्तु किञ्चित् वाक्यं वाक्यं दृष्ट्वा झटिति अर्थं वदामि तत्र सः किं वदति यत्र उपसर्जन पदार्थः उपसर्जन इत्युक्ते अप्रधानः तत्पुरुषसमासः उत्तरपदप्रधानः अस्ति इत्युक्ते तत्पुरुषसमासे उत्तरपदस्य प्राधान्यम् अतः पूर्वपदम् अप्रधानम् तस्यैव निर्देशः उपसर्जनम् इत्यनेन क्रियते अतः यत्र उपसर्जन पदार्थः इत्युक्ते यत्र पूर्वपदं ससम्बन्धी इत्युक्ते नित्यसापेक्षम् पूर्वपदं नित्यसापेक्षं भवेत् इति नास्ति उत्तरपदं तु नित्यसापेक्षं भवेदेव परन्तु पूर्वपदम् अपि यत्र नित्यसापेक्षम् अस्ति तत्र द्वैविधा there are two types of relations that coexist if the purva pada is also nitya sambandhi tarhi tatra द्वयोः प्रकारयोः सम्बन्धः वर्तते तत्र मया चित्ररूपेण अत्र निर्दिष्टमस्ति देवदत्तस्य गुरोः एंड कुलम् इति तत्र त्रीणि पदानि वर्तन्ते तत्र गुरोः इति शब्दः देवदत्तस्य गुरोः इत्यस्य एकदेशः सः नित्यसापेक्ष शब्दः गुरोः कुलम् इत्यस्य पूर्वपदरूपेण सः प्रयुज्यते अयम गुरोः इति शब्दः ससम्बन्धिकः तस्यापि देवदत्तस्य इत्यनेन सम्बन्धः अस्ति अतः ससम्बन्धिकः तत्र द्वैविधा टू टाइप्स ऑफ रिलेशंस एग्जिस्ट सापेक्षः अपि समस्यते इति एका सो गुरोः एंड कुलम् इत्यनयोर्मध्ये समासः भवति इति प्रथम संबंधः सापेक्षः अपि समस्यते इति एका अस्यैव अग्रे वर्णनं दत्तमस्ति प्रधान पदार्थस्य इत्युक्ते कुलम् इत्यस्य कुलादेः इत्युक्ते कुलम् इत्यस्य गुर्वादिना इव देवदत्तादिना अपि सम्बन्धः kulam is actually related to both of them together what we have been saying again and again tatra pada samudayasya anvayah bhavati so kulam is related to guroho and kulam is related to devadattasya प्रधान पदार्थस्य कुलादेः इत्युक्ते कुल इति प्रधान पदार्थः तस्य गुर्वादिना इत्युक्ते गुरु इति शब्देन यः सम्बन्धः तथैव देवदत्त शब्देन अपि सम्बन्धः स च गुरुणा सह उत्पत्तिगर्भः it begins from guru it is not directly related to devadattasya it originates from guru and goes all the way till devadattasya स च गुरुणा सह उत्पत्तिगर्भः so that is one type of sambandha. The first type of sambandha is between kulam and guroho and that guroho is linked to devadattasya parantu samase tasya chintanam na kriyate. अपरः सम्बन्धः कः इति चेत् देवदत्तस्य इति शब्दस्य गुरुकुलम् इत्यनेन सह सम्बन्धः once the samasa is created the devadatta word will now come in contact with the entire samastapada devadatta gurukulam अतः देवदत्तेन सह देवदत्तः इति शब्दः तदीय गुरु उत्पाद्यत्व रूपो गुरुघटितः इत्युक्ते गुरुकुलम् इति
सः शब्दः यस्मिन् गुरु इति एकं पदं विद्यते तादृशः शब्दः देवदत्त इत्यनेन सह समस्यते इति न केवलं सम्बन्धे विद्यते इति आशयः। अनेन प्रकारेण अत्र प्रथमः सम्बन्धः गुरोः तथा कुलम् इत्यनयोर्मध्ये, द्वितीयः सम्बन्धः देवदत्तस्य तथा गुरुकुलम् इत्यनयोर्मध्ये, सः एव विषयः भर्तृहरण अपि अत्र निर्दिष्टः अस्ति। सम्बन्धि शब्दः सापेक्षः इत्युक्ते गुरोः इति शब्दः नित्यं कुलमित्यनेन समस्यते, वाक्यवत् सा व्यपेक्षा वृत्तौ अपि न हीयते इत्युक्ते एतादृशः समासः क्रियते चेदपि अर्थे परिवर्तनं न भवति। वृत्तौ समासवृत्तिः क्रियते चेदपि वाक्यवद् यः अर्थः देवदत्तस्य गुरोः कुलम् इति वाक्यस्य यः अर्थः सः एव अर्थः वृत्तिः समासवृत्तिः क्रियते चेत् देवदत्तस्य गुरुकुलम् इत्यनेन अपि सिद्ध्यति, तर्हि एतादृशः समासः करणीयः इति आशयः। समुदायेन सम्बन्धः येषां गुरुकुलादिना, कुलम् इत्यत्र समुदायेन सह सम्बन्धः अस्ति, तथापि संस्पृश्य अवयवान्, तत्र अवयवान् पृथग् रूपेण विचिन्त्य एकेन अवयवेन सह युज्यते, तद्वता सह एकेन अवयवेन सह तस्य अवश्यं समासः भवितुम् अर्हति इति अत्र प्रौढमनोरमायाः पङ्क्तेः परिच्छेदस्य आशयः। अनेन प्रकारेण अत्र अस्मिन् पाठे समासे एकदेशान्वयः कुत्र न भवति, सविशेषणानां वृत्तिर्न, जानक्याः सीतायाः इत्यत्र नित्यसापेक्षत्वं नास्ति, अतः तत्र समासः न भवति, परन्तु देवदत्तस्य गुरोः कुलम् इत्यत्र नित्यसापेक्षत्वमस्ति, पूर्वपदस्य नित्यसापेक्षत्वमस्ति, अतः अत्र समासः भवति। अनेन प्रकारेण समासे एकदेशस्य वन पार्ट इत्यस्य कुत्र अन्वयः भवति कुत्र अन्वयः न भवति इति सर्वम् अस्मिन् लेखे विस्तरेण चर्चितं वर्तते। अत्रैव भवतां पुस्तके विद्यमानः 80+ पाठः समाप्तः। ओके, पुरुषः कश्चन प्रश्नः अस्ति। पुरुषः इति पदे सम्बन्धस्य अपेक्षा अस्ति किम्? तत्र मया उक्तं पुरुषः इत्यस्य अर्थः मैन् इति नास्ति, सेवकः दासः इति अस्ति, अतः कस्य सेवकः कस्य दासः इति तत्र अपेक्षा अवश्यं वर्तते। नो चेत् समासे उत्तरपदरूपेण यत्र शब्दः अस्ति तत्र अवश्यं तस्य सम्बन्धस्य अपेक्षा वर्तते एव इति स्वीकर्तव्यम्। पत्रिका पठनान्तरम् इति साधु अस्ति वा? पत्रिकायाः पठनान्तरं, पत्रिका पठनान्तरम् इति अवश्यं साधुत्वं प्राप्नोति। अत्र कश्चन प्रश्नः अस्ति, आकाङ्क्षादिवशात्, तत्र आकाङ्क्षादि इति एकः शब्दः, वश इति अपरः शब्दः, तस्य पञ्चमी एकवचनं रामात् बालात्, अनेन प्रकारेण आकाङ्क्षादिवशात्, आकाङ्क्षादिवश इत्युक्ते आकाङ्क्षादि विषयः यत्र आकाङ्क्षा वर्तते इति आशयः। Okay, somebody is saying last two lines of chapter number 179. Oh, so what he says is Nayam Pruthak Samasaha. That's exactly, I have already written it on the slide. Ayam Samasaha Pruthak Bheda Rupena Na Pariganyate. That's exactly what he's written. न अयम पृथक समासः अलुक नित्य समासादयः इव अयमपि. सो अलुक समासः इति चतुर्णावेव समासानाम् एकः प्रकारः अलुक समासः, सः भिन्नः भेदः नास्ति। नित्य समासः इति अपि चतुर्णामेव समासानां कश्चन अन्यः भेदः। अनेनैव प्रकारेण अयम् असमर्थ समासः अपि पृथग् रूपेण न परिगण्यते। तत्पुरुष समासे एव केचन अलुक समासाः सन्ति, नो चेत् बहुव्रीहि समासे कण्ठे कालः इति अलुक समासः अस्ति, तत्र सप्तम्याः अलुक भवति। नो चेत् नित्य समासः कदन्नम् इति नित्य समासः अस्ति, सः तत्पुरुष समासस्य भेदः। अनेनैव प्रकारेण असमर्थ समासः अपि अन्येषां प्रकाराणाम् एव कश्चन भेदः इति आशयः। ओके, असूर्यं पश्य
how can pasha kriyapadena समासः? ओके, वेयर इज दैट? ओके, तत्र प्रश्नः अस्ति असूर्यं पश्य इत्यत्र कीदृशः समासः? So that's a complex question to answer because it needs a significant amount of background in the Krudanta Prakaranam. Just take my words for it. Asuryam and Pashya come together. That type of samasa is called Upapada samasa. It's written over here. Asurya plus Drusha plus Khasha इति एकत्र रूपेण आगच्छति चेत् उपपद समासः सिद्ध्यति. You need to know what an upapada samasa is. That will take a while, but take my words for it. It is called upapada samasa. असूर्यं पश्य इत्यत्र विभक्तिः दृश्यते, विभक्तिः नास्ति. सो प्रश्नः, असूर्यं पश्य इत्यत्र विभक्तिः दृश्यते, सूर्यम् इति विभक्तिः नास्ति, तत्र मुमागमः इति कश्चन आगमः भवति. So again, all this is the complex aspects of Krudanta Prakaranam out of the context. Just take it for granted that asuryam pasya is a samasa. You are not expected to know the vigraha of this samasa. You are not expected to know the pratyay behind it. Take it granted, it is a khash pratyayanta upapada samasa. Prakriya brings a mumagama over there. Asuryam pasya iti shabdah siddhyati. Arurudvishadajantasya mum iti sutram anena mumagamah bhavati.